स्वागतम शुभ स्वागतम सर्वेभ्यः छात्रेभ्यः प्रिय छात्राः अद्य अष्टम्यां कक्षायां क्षम्यतम अद्य सप्तम्यां कक्षायां नवमं पाठं पठामः। नवमः पाठः अस्ति अहम् अपि विद्यालयं गमिष्यामि। माय डियर स्टूडेंट्स, वेलकम टू ऑनलाइन क्लासेस। इन द क्लास सेवेंथ वी आर गोइंग टू डिस्कस द लेसन नंबर 9। The name of the lesson is Aham Api Vidyalayam Gamishyami. So in the beginning we will read the complete lesson and we will discuss the exercises given in the textbook. Sarvebhyah punah ekvaram swagatam. Navamaha patah Aham Api Vidyalayam Gamishyami. Malini prativeshinim prati Girije mama putraha matula gruham prati prasthitah. काचित् अन्यां कामपि महिलां कार्यार्थं जानासि तर्हि प्रेषय। गिरिजा आम सखी, अद्य प्रातः एव मम सहायिका स्वसुतायाः कृते कर्मार्थं पृच्छति स्म। श्वः प्रातः एव तया सह वार्तां करिष्यामि। अग्रिमे दिने प्रातःकाले षड्वादने एव मालिन्याः गृहघण्टिका आगन्तारं कमपि सूचयति। मालिनी द्वारम् उद्घाटयति, पश्यति यत् गिरिजायाः सेविकया दर्शनया सह एका अष्टवर्षदेशीया बालिका तिष्ठति। दर्शन महोदये, भवती कार्यार्थं गिरिजा महोदयां पृच्छति स्म। कृपया मम सुतायै अवसरं प्रदाय अनुगृह्णातु भवती। मालिनी परमेशा तु अल्पवयस्का प्रतीयते, किं कार्यं करिष्यत्येषा? अयं तु अस्याः अध्ययनस्य क्रीडनस्य च कालः। दर्शन एषा एकस्य गृहस्य सम्पूर्णं कार्यं करोति स्म। सः परिवारः अधुना विदेशं प्रति प्रस्थितः। कार्याभावे अहमेतस्य कार्यमेव अन्वेषयामि स्म, येन भवत्सदृशानां कार्यं प्रचलेत्, अस्मत्सदृशानां गृहसञ्चालनाय धनस्य व्यवस्था अपि भवेत्। मालिनी परम् एतत्तु सर्वथा अनुचितं, किं न जानासि यत् शिक्षा तु सर्वेषां बालकानां सर्वासां बालिकानां च मौलिकः अधिकारः। दर्शन महोदये, अस्मत्सदृशानां तु मौलिकाः अधिकाराः केवलं सोदरपूर्तिरेव अस्ति। एतस्य व्यवस्थायै एव अहं सर्वस्मिन् दिने पञ्चषट् गृहाणां कार्यं करोमि। मम रुग्णः पतिः तु किञ्चिदपि कार्यं न करोति, अतः अहं मम पुत्री च मिलित्वा परिवारस्य भरणपोषणं कुर्वः। अस्मिन् महार्गता काले मूलभूत आवश्यकतानां कृते एव धनं पर्याप्तं न भवति, तर्हि कथं विद्यालयशुल्कं गणवेशं पुस्तकान्यादीनि क्रेतुं धनम् आनेष्यामि? मालिनी अहो, अज्ञानं भवत्याः, किं न जानासि यत् नवोत्तरद्विसहस्रतमे वर्षे सर्वकारेण सर्वेषां बालकानां सर्वासां बाल्यानां कृते शिक्षायाः मौलिकाधिकारस्य घोषणा कृता, यत् अनुसारं षड्वर्षेभ्यः आरभ्य चतुर्दशवर्षपर्यन्तं सर्वे बालाः समीपस्थं सर्वकारीयं विद्यालयं प्राप्य न केवलं निःशुल्कं शिक्षामेव प्राप्स्यन्ति, अपि तु निःशुल्कं गणवेशं पुस्तकानि पुस्तकस्यूतं पादत्राणं मध्याह्नभोजनं छात्रवृत्तिम् इत्यादिकं सर्वमेव प्राप्स्यन्ति। दर्शन अप्येवम् आश्चर्येण मालिनीं पश्यति। मालिनी आम् वस्तुतः एवमेव। दर्शन कृतार्थतां प्रकटयन्ति अनुगृहीतास्मि महोदये एतत् बोधनाय। अहम् अद्यैव अस्याः प्रवेशं समीपस्थे विद्यालये कारयिष्यामि।
दर्शनायाः पुत्री उल्लासेन सह अहं विद्यालयं गमिष्यामि अहमपि पठिष्यामि इत्युक्त्वा करतलवादनसहितं नृत्यति मालिनीं प्रति च कृतज्ञतां ज्ञापयति. ऐ होप् आल् आफ् यू अण्डर्स्टुड् द लेसन् वेरि वेल्. Yes, sir. Yes, shall we continue for the exercises? Yes, sir. Yes. Yes, let, sir. Yes, yes, let sir. Let us see the meanings and we will continue with the exercises. Prativeshini, padosan, neighbor. Preshaya, bijwado, send. Shuvaha, aane wala kal, tomorrow. Gruha ghantika, ghanti, calling bell. This is the कालिंग बेल. अष्टवर्ष देशीय लगभग 8 साल की अप्रॉक्सिमेटली 8 इयर्स ओल्ड. क्षमा समर्था एबल टू. इट इज नॉट द फॉरगिविंग हियर. क्षमा मीन्स एबल टू केपेबल. भवत् सदृशानाम आप जैसे लोगों का. लाइक पीपल लाइक यू. अस्मत् सदृशानाम हम जैसे लोगों का. पीपल लाइक अस. स्वोदर पूर्तिरेव स्व अधिकम. उदर पूर्ति ही अधिकम एव. अपना पेट भरने का. सो अरेंजिंग फूड दैट मीन्स अरेंजिंग फॉर द स्टमक दैट इज द फॉर फूड. मद्यपह शराब पीने वाला ड्रंकर. महार्घता काले महंगाई के समय में. In today's age of dearness, costly living. Padatranam, jute, shoes. So we are going to start now. Abhyasaha. Uchcharanam kurta. I will repeat as if I will assume that second time you are telling. Agrima dine. Shadvadane. अष्टवर्ष देशीया अनुगृह्णातु भवत्सदृशानां गृहसञ्चालनाय व्यवस्थायै महार्घता काले अद्यैवास्याः करतलवादसहितम्. सो नाउ आई विल बी आस्किंग वन बाय वन. सो ओनली दैट बाय हूज नेम आई टेक विल आंसर द क्वेश्चन. द्वितीयः प्रश्नः अस्ति एकपदेन उत्तराणि लिखत. प्लीज आंसर विथ वन वर्ड ओनली. द फर्स्ट क्वेश्चन गोस टू कृष्ण कुमार झा. गिरिजायाः गृहसेविकायाः नाम किमासीत्. गिरिजायाः गृहसेविकायाः नाम किमासीत्. कृष्ण कुमार झा वन वर्ड आंसर. कृष्ण कुमार झा सर मालिनी अशुद्धम. अनीश अनीश खिलेदार. गिरिजायाः सेविकायाः नाम किम् आसीत्. व्हाट वाज द नेम ऑफ दिस गिरिजास सर्वेंट्स नेम. What was the name of Girija's servant? Sir, can I tell? Anish, Nasti Uttaram, Vadatu, Aryan Malik. Sir, Darshana. Darshana. Please note down. Darshana is the right answer. Uttamam. Prashnahasti Girijayaha Sevikayaha Nama Kim Asit. Uttaram, Darshana. Next question. टू हेमंत. दर्शनायाः पुत्री कति वर्षीया आसीत्.
Darshana's daughter. How old was she? 8 years or 8 years. Uttamam. Uchchaihi vadatu. Loud. Ashtavarsha deshiya. Ashtavarsha athava ashtavarshiya. Uttamam. Samichinam. Good. Punaha dvitiyaha prashnaha darshanayaha putri kati varshiya asit. Please note down the answer. Ashtavarshiya. Athava in the textbook it is given ashtadarsha ashtavarsha deshiya. See here. In the first example, in the first exercise, third word. Can you see? Ashtavarsha deshiya. Good. Next question to Nitish. Adhyatve shiksha asmakam kidrushaha adhikaraha. Adhyatve shiksha asmakam kidrushaha adhikaraha. Nowadays, what kind of right is the education? Nitish, uttaram vadatu. Nasti uttaram. Ayush, can you tell? So can I tell? Yes, Prince vadatu. Prince vadatu. Maulikaha. Maulikaha. Uttamam. The answer is Maulikaha. Beautiful. Adhyatve shiksha asmakam kidrushaha adhikaraha. Uttaram Maulikaha. Prince Samyak Uttaram Dattavan. Next question to Uncle Solanki. Darshanayaha putri katham nrityati. Darshanayaha putri katham nrityati. How does Darshana's daughter dance? Uncle Solanki vadato. Uttamam, uttamam, samichinam. Very good. This is the answer. See here. Karatala vada sahitam. In the first exercise, last word. Very good. Darshanayaha putri katham nrityati. Uttaram karatala vada sahitam. Karatala vada sahitam. Very good, Uncle Solanki. Next. Purna vakyena uttarata. Next question should be answered in full sentence. This question is Patil Devesh Reddy. Ashtavarsha deshiya darshanayaha putri kim samartha asit. 8 years old Darshana's daughter was capable of doing what? Patil Devesh Reddy. Devshesh Reddy. Nasti uttaram? Sir, I don't. Okay, chinta nasti. Gopal Gautam, Viresh Gautam. Kaha vadati uttaram? Anish. Vadat. Kinchit uchchaihi vadatu. Yes, Anish. Not audible. Krishna, can you tell? Not audible. So I will be giving the answer. Ashtavarsha deshiya darshanayaha putri sampurna gruhasya karyam kartum samartha asit. I will show you the answer.
गृहस्य संपूर्णं कार्यं कर्तुं समर्था आसीत्। दिस इज द आंसर, दिस इज हाइलाइटेड, यू कैन सी हियर। गृहस्य संपूर्णं कार्यं, वंस अगेन आई विल रिपीट विद द क्वेश्चन। अष्टवर्षदेशीया दर्शनायाः पुत्री किं समर्था आसीत्। अष्टवर्षदेशीया दर्शनायाः पुत्री सम्पूर्णकुटुम्बस्य कार्यं कर्तुं समर्था आसीत्। इज इट क्लियर? नेक्स्ट, दर्शना कति गृहाणां कार्यं करोति स्म। दर्शना कति गृहाणां कार्यं करोति स्म। ईश्वरी, कैन यू आंसर ईश्वरी? नॉट देयर। जयवर्धन सिंह, ओके, प्लीज राइट डाउन द आंसर। दर्शना पंच षट गृहाणां कार्यं करोति स्म। दर्शना पंच षट गृहाणां कार्यं करोति स्म। नेक्स्ट क्वेश्चन, नेक्स्ट क्वेश्चन फॉर आर्यन मलिक। मालिनी स्वप्रतिवेशिनीं प्रति किं कथयति। मालिनी स्वप्रतिवेशिनीं प्रति किं कथयति। व्हाट डज मालिनी टेल्स टू हर नाइबर। मालिनी स्वप्रतिवेशिनीं प्रति कथयति। सो दैट फुल सेंटेंस विल कम। यू सी द टेक्स्ट बुक, शैल आई शो? सर वेट, शैल आई सी। गिरजा, मम पुत्रः मातृगृहं प्रति प्रस्थितः। काचित् अन्यां कामपि महिला कार्यार्थं जानासि त्रेहि प्रेष्य। तर्हि प्रेष्य, सी आई हैव हाइलाइटेड, दिस इज द आंसर। ओके सर। सो नाउ यू रीड। मालिनी प्रतिवेशिनीं प्रति कथयति। अन्यां कामपि महिला कार्यार्थं जानासि त्रेहि प्रेष्य। तर्हि प्रेष्य, उत्तमं, समीचीनं, गुड। नेक्स्ट क्वेश्चन, अनीश। कुत्र अस्ति वा? अद्यत्वे छात्राः विद्यालये किं किं निःशुल्कं प्राप्नुवन्ति। अनीश किलेदर्, अद्यत्वे छात्राः किं किं निःशुल्कं प्राप्नुवन्ति। अद्यत्वे छात्राः मध्याह्नभोजनं प्रसिद्धमस्ति। एतत् उत्तरं, मध्याह्नभोजनं सि पुस्तकं, सि हियर्, निःशुल्कं, निःशुल्कं गणवेषणं, गणवेषणं, दिस् इस् आन्सर्। पुस्तकानि, पुस्तकस्यूतं, पादत्राणां मध्याह्नभोजनं, छात्रवृत्तिं, सर्वमेव प्राप्नुवन्ति। उत्तमं, समीचीनं, वेरी गुड, सम्यक् पठितवान्। सो थर्ड, अनंतर अभ्यासं प्रति चलामः। सर, यस आर्यन। सर, व्हाट डस कृति मीन? कृति, कृति, कृते, कृते फॉर यू।
आर्यन मालिकस्य कृते अहम् लेखनीं ददामि टू आई विल गिव पेन टू आर्यन मलिक कृते यस यस अग्रे चलामः व्हाट हेमंत निःशुल्कम् without fee without paying shulkam means fees you pay for the school nishulkam means there is no fee free is it in the government school freely they will give you the uniform yeah. they will give the education they will give you the shoes and midday meal also free midday meal madhyana bhojanam means midday meal these are all the things which will come free in the government school yes sir ha huh. last thing that sir can you suggest me any grammar book of sanskrit that I can buy grammar book since you are in bangalore there is a place called aksharam in girinagar there you will get many books yes sir hmm? चतुर्थः अभ्यासः रेखाङ्कितपदम् आधृत्य प्रश्ननिर्माणं कुरुत डिपेण्डिङ्ग् अपान् द अण्डर्लैन्ड् वर्ड् प्लीस् फ्रेम् द क्वशन्स् दिस् कैण्ड् आफ् एक्ससैज् विल् कम् इन् द नौ टर्म् वन् एक्साम् आल्सो ऐ हव् टोल्ड् यू न टर्म् वन् जस्ट् लैक् पि टि टु सेम् पेटर्न् क्वशन् अण्ड् आन्सर्स् विल् नाट् कम् remaining everything will come as it is pattern is the same okay idani prathamah prashna malinim dwaram udghatayati malini dwaram udghatayati malini opens the door so how will you frame the question who opens the door yes aryan मालिनी द्वारम् उद्घाटयति सर कः इस् फर् पुल्लिङ्ग मालिनी इस् अ स्त्री का द्वारम् उद्घाटयति मालिनी ओपन्स् द डोर् हू ओपन्स् द डोर् का द्वारम् उद्घाटयति उत्तमम् नेक्स्ट् नेक्स्ट् वन् इस् फर् will answer Nitish are you there yes sir yes shiksha sarvesham balanam maulikah adhikarah sarvesham balanam balasya balayoho balanam shashti vibhakti bahuvachanam balasya balayoho balanam kasya kayoho kesham sir kesham very good शिक्षा केषां मौलिकः अधिकारः इन् प्लेस् आफ् सर्वेषां बालकानां यु शुड् रैट् केषां वेरि गुड् तृतीयः प्रश्नः दर्शन आश्चर्येण मालिनीं पश्यति मालिनीं द्वितीयविभक्ति एकवचनं स्त्रीलिङ्गे सो इट् विल् बिकम् दर्शन आश्चर्येण काम पश्यति मालिनीम काम प्लीज नोट डाउन नेक्स्ट फोर्थ वन दर्शना तस्याह पुत्री च मिलित्वा परिवारस्य भरण पोषणं कुरुतः स्म परिवारस्य कस्य कस्य परिवारस्य कस्य इति भवति